प्रवाह पावितस्थले घलेवलम्ब्य लम्बिताम्बुजङ्गतुङ्गमालिकां ढमड्ढमड्ढमन्निनादमड्ढमर्वयं चकार चण्डताण्डवं तनोतु न शिव शिवम् जटाकटाह सम्भ्रम भ्रमन्निलिम्पनिर्जरी विलोलवीचि वल्लरी विराजमानमूर्धनि धगद्धगद्धगज्ज्वलल्ललाटपट्टभावके किशोरचन्द्रशेखरे रतिप्रदक्षिणम् मम धराधरेन्द्रनन्दिनी विलासबन्धुबन्धुर स्फुरद्दिगन्तसन्तति प्रमोदमानमानसे कृपाकटाक्षधोरणी निरुद्धदुर्धरापदि क्वचित् दिगम्बरे मनोविनोदमेतु वस्तुनि जटाभुजङ्गपिङ्गळस्फुरद्फणामणि प्रवाहदम्बकुङ्कुमद्रव प्रलिप्तदिग्वधूमुखे मदान्तसिन्दुरस्फुरत्पगुत्तरीयमेधुरे मनोविनोदमद्भुतं विवर्तु भूतभर्तरी अन्नपूर्णा समेत उमापार्थिवलिंगेश्वर भगवान की जय। ओम केशवाय स्वाहा, ओम नारायणाय स्वाहा, ओम माधवाय स्वाहा, ओम गोविंदाय नमः, ओम विष्णुवे नमः, पुरुषोत्तमाय नमः, मधोक्षराय नमः, नारसिंहाय नमः, अच्युताय नमः, जनार्दनाय नमः, उपेन्द्राय नमः, हरये नमः, श्रीकृष्णाय नमः, श्रीकृष्णपरब्रह्मणे नमो नमः। उत्तिष्ठन्तु भूतपिशाचाः एते भूमिवारकाः एतेषामरोधेन नमः कर्मसमारभे प्राणायामे विनियोगः ओमाभूर्ज्योतिरसोऽमृतं ब्रह्मभूर्भुवस्वरो यजमानस्य मम उपात्तसमस्तदक्षय द्वारा श्री परमेश्वरमूर्तिस्य परमेश्वर प्रीत्यर्थम् अन्नपूर्णा समेत उमापार्थिव कोटिलिंगेश्वर स्वामी देवतामूर्तिस्य अन्नपूर्णा समेत उमापार्थिव कोटिलिंगेश्वर स्वामी देवता प्रीत्यर्थं वेमुल वंशोद्भवस्य चरुकुलगोत्रोद्भवस्य प्रशांत रेड्डी नामधेयस्य धर्मपत्नी सौभाग्यवती आयुष्मती नीरजा रेड्डी नाम्ने पुत्रस्य पूजित नामधेयस्य धर्मपत्नी कुटुम्बस्य सपरिवारस्य मम यजमानस्य गृहे क्षेमस्थैर्यविजयारोग्य ऐश्वर्याभरसिद्ध्यर्थं धर्मात्मकामोक्षसिद्ध्यर्थं श्री प्रत्यञ्जला देवता यदाशक्ति अर्चन पूजनं च करिष्ये। ओम ज्येष्ठराजं ब्रह्मणां ब्रह्मणस्पद आनश्चन्द्रन्नोतिभिस्सीदसादनं ओम नमस्ते विश्वेश्वराय महादेवाय त्र्यंबकाय त्रिपुरान्तकाय त्रिकाग्निकालाय कालाग्निरुद्राय नीलकण्ठाय मृत्युञ्जयाय सर्वेश्वराय सदाशिवाय श्रीमन्महादेवाय नमः। सर्वेश्वरान्ये शान्तपदे नमो नमः। वृक्षेभ्यो हर्येशेभ्यो पशूनां पदे नमो नमः। सुन्दराय श्रीमदेवतीनां पदे नमो नमः। वृषाय व्याध्यानां पदे नमो नमः। हरिकेशाय पवित्रे पुष्टानां पदे नमो नमः। देवतानां पदे नमो नमः। रुद्राय दाविने क्षेत्राणां पदे नमो नमः। रुद्राय अन्त्यानां पदे नमो नमः। पुरोहिताय सर्वदे पुरुषाणां पदे नमः। लक्षाणां पदे नमो नमः। भवन्ते वार्योषधीनां पदे नमो नमः। उच्चैर्वशायाक्षेपदीनां पदे नमो नमः। श्रीलाय सत्त्वानां पदे नमो नमः। व्याधनां व्याधीनां पदे नमो नमः। स्वाञ्चनेनां पदे नमो नमः। विघ्नेश्वरनां पदे नमो नमः। वञ्चिते स्थायिनां पदे नमो नमः। अन्यानां पदे नमो नमः। कालभ्योजकालभ्योजतां पदे नमो नमः। अक्रञ्चरमुकुन्दानां पदे नमो नमः। पदे नमो नमः। प्रजानेभ्यश्च वो नमो नमः। आशीनेभ्यश्च वो नमो नमः। संभवेभ्यश्च वो नमो नमः। आशीनेभ्यश्च वो नमो नमः। सभ्योदावद्भ्यश्च वो नमो नमः। सभाभ्यश्च वो नमो नमः। अश्वेभ्यो अश्वपतिभ्यश्च वो नमः।
विद्यन्तेभ्यश्चो नमो ऊनाभ्यश्चुम्मदेभ्यश्चो नमो नमो वृषेभ्यो वृषपतिभ्यश्चो नमो नमो व्रातेभ्यो व्रातपतिभ्यश्चो नमो नमो गणेभ्यो गणपतिभ्यश्चो नमो नमो गुरुभ्यो विश्वरूपेभ्यश्चो नमो नमः महाद्याक्षुल्लकेभ्यश्चो नमो नमो देभ्यश्चो नमो रतेभ्यो रतपतिभ्यश्चो नमो नमः सेनाभ्यो सेनानिभ्यश्चो नमो नमो तक्षभ्यो रथकारेभ्यश्चो नमो नमो क्रीडालेभ्यो कर्मालेभ्यश्चो नमो नमो बुद्धिष्टेभ्यो निशालेभ्यश्चो नमो नमः सुष्मद्भ्यो धर्मालेभ्यश्चो नमो नमो नमः अन्नपूर्णा समेत उमा पार्थिव कोटिलिंगेश्वर स्वामी नमः तत्पुरुषाय विद्महे महादेवाय धीमहि तन्नो रुद्रः प्रचोदयात् तत्पुरुषाय विद्महे चक्रदण्डाय धीमहि तन्नो नन्दिः प्रचोदयात् तत्पुरुषाय विद्महे महाभोगाय धीमहि तन्नो शेषः प्रचोदयात् ईशा सर्वविद्यानां ईश्वरः सर्वभूतानां ब्रह्माधिपतिः ब्रह्मा शिवो मे ॐ नमः शिवाय सदा शिवं भजाम्यहं सदा शिवं भजाम्यहम् ॐ नमः शिवाय सहस्रलोचन प्रभृत्य शेषलेखशेखर प्रसूलधूलितोरणीलितोसराङ्घ्रिपीठं भुजङ्गराजमालया निबद्धजाटजूटक श्रियै चिराय जायतां चकोरबन्धुशेखर ज्वलद्धनञ्जय स्फुलिङ्गभाविपीतपञ्चसायकं नमन्निलिम्पनायकं सुधामयूखलेखया विराजमानशेखरं महाकपालि सम्पदे शिरोज यदि शक्नवा ममाध्याय तस्मै समारुक्ष देवा मम तुनः परिञ्जमावसर्वा मम सुवादो अपामृषन्वा श्रीरविन्द्रा पर्वताय वन्नस्पन्नो विश्वे वरिवस्सन्तु देवा शतञ्जीवशरदो वत्समानपित्यपिदिकमो भवति चयमिति शतं दीर्घामायुः अग्ने यतस्मिन् यदसे ममर्पयेन्द्रावती मम च देवि वावः अयं मूर्ध्ना परमेष्टि शिवंशाः समानानामुत्तमश्लोकोऽस्तु यावद्वक्षसि केशवस्य कमला यावस्य शम्भोरुमान् वामाङ्गे कमलासनस्य वदने वाणीरसम्राजिते तावत्तं कुलपुत्रपौत्रविवत् लक्ष्मीश्चिरञ्जीवितम् वामाङ्गे वामभागे उमा पार्वती सहित यावत्पर्यन्तं सम्राजिते नरगणकसमुद्धे धान्यमैश्वर्यबुद्धि सदेन पशुबुद्धि कौशलं धर्मबुद्धि तदिवोदं मङ्गलं शास्त्रं च दीर्घायुरारोग्यमक्षरसम्पदा देवद्विजप्रसादेन सर्वे अर्था भवन्तु ते पश्यति पुत्रं पश्यति पौत्रं रक्षणया पशुभिर्मिथुने जायते यस्वैवं विदुषोऽग्निहोत्रं ज्योति यौतेन एवं वेद शतमानं भवति शतायुः पुरुषः शतेन्द्रिय आयुष्येन्द्रिये नदिदिश्यति पश्चिमं वार्ता सबला संवेदोक्तं परिपूर्ण आयुष्याभिवृद्धिरस्तु यजमानस्य कोटिलाभप्राप्तिरस्तु अन्नपूर्णा समेत उमा पार्थिव कोटिलिंगेश्वर स्वामी देवता सत्यंगिरा माता देवता अनुग्रह प्रसाद सिद्धिरस्तु स्वस्ति प्रजाभ्य परिपालयन्तां न्यायेन मार्गेण महिमहेशा गोब्राह्मणेभ्यः शुभमस्तु नित्यं लोकाः समस्ताः सुखिनो भवन्तु लोकाः समस्ताः सुखिनो भवन्तु काले वरदतु पर्जन्या पृथिवी सस्यशालिनी देशोऽयं शोभरहितः ब्राह्मणाः सन्तु निर्भया अपुत्राः पुत्रिणः सन्तु पौत्रिणः अदनाः सुदनाः सन्तु जीवन्तु शरदां शतम् धर्मस्य विजयोस्तु अधर्मस्य नाशोस्तु पाणिनां सद्भावनास्तु विश्वस्य कल्याणोस्तु लोकाः समस्ताः सुखिनो भवन्तु लोकाः समस्ताः सुखिनो भवन्तु समस्त सन्मङ्गलानि भवन्तु
अन्नपूर्णा समेत कोटिलिंगेश्वर भगवान की जय, सत्यंगिरा माता की जय। అనుకున్న విధంగా మూడవసారి ముచ్చటగా మన సార్ హ్యాట్రిక్ సాధించాలి. కేసీఆర్ సార్ కూడా గెలవాలని మనం కొబ్బరికాయ ముడుపు పెట్టినాం. మనం అనుకున్న ప్రకారంగా ఇద్దరు గెలిచేది. మనం ముఖ్యమంత్రి కావాలని మళ్ళా కట్టాలి. సంకల్పంగా గెలవాలని కట్టినాం, ఇద్దరు కలిసేది. ఆ రకంగా మరి సార్ కూడా సార్ ఆరోగ్యం కోసం కూడా धनञ्जयाहुतीकृत प्रचण्ड पञ्चसायके धराधरेन्द्र नन्दिनी कुचाग्र चित्र पत्रकार कल्पनैक शिल्पिनी त्रिलोचने रतिर्मम नवीन मेघमण्डली निरुद्ध दुर्धर स्फुरत् कुहूनिशीतिनी तम प्रबन्ध बद्ध कन्दर निलिम्ब निर्झरीधरस्तनोतु कृत्ति सिन्धुर धरानिधान बन्धुर श्रियं जगद्गुरन्दर అనేన యథాశక్తి ప్రత్యంగిరా హోమ సంపూర్ణతా సిద్ధ్యర్థం పూర్ణాహుతి హోమం కరిష్యే మమ. ఓం పూర్ణమదం పూర్ణమిదం పూర్ణాత్ పూర్ణముదచ్యతే పూర్ణస్య పూర్ణమాదాయ పూర్ణమేవావశిష్యతే. పూర్ణమదం పూర్ణమిదం పూర్ణాత్ పూర్ణముదచ్యతే పూర్ణస్య పూర్ణమాదాయ పూర్ణమేవ వశిష్యతే. ఓం కృష్ణవర్ణే మహాద్రూపే బృహత్కర్ణే మహాబలే దేవి దేవి మహాదేవి మమ శత్రు వినాశయ స్వాహా. విఘ్నేశ్వర భగవాన్ की जय। ओम वसोपवित्रमसि सुतदारं वसोपवित्रमसि सहस्रदारं कामवृक्ष स्वाहा. आज्येन जुहोति तेजो वा आज्यं तेजो वसोर्धार कामानेव वरन्दे कामानेव वरन्दे स्वाहा. सरस्वत्यै नमः स्वाहा. देवसवितप्रासावि शतमानं भवति शतायुष्पुरुषस्येन्द्रिय आयुष्येवेन्द्रिये प्रतिष्ठति. संघप्रान्ता सर्वासन्तु वेदोक्तं परिपूर्णायुष्याभिवृद्धिरस्तु. यजमानस्य कोटिलाभप्राप्तिरस्तु. प्रफुल्लनीलपङ्कज प्रपञ्चकारिमप्रभावलम्बिकण्टकन्दलि रुचिप्रबद्धकन्दरं स्मरच्चिदं पुरच्चिदं भवच्चिदं मखच्चिदं गजच्चिदान्धकच्चिदं तमन्तकच्चिदं भजे. अखर्व सर्वमङ्गला कलाकदम्बमञ्जरी रसप्रवाहमाधुरी विजृम्भणा मधुव्रतं स्मरान्तकं पुरान्तकं भवान्तकं मखान्तकं गजान्तकान्तकान्तकं त्वमन्तकान्तकं भजे. प्रभद्भुजङ्गमश्वस विनिर्गमत्क्रमस्फुरत्करालभालव्यभामित्वनं मृदङ्गतुङ्गमङ्गल परिक्रम प्रवर्तित प्रचण्ड ताण्डव शिव.